श्रीतुलसीस्तोत्रं जगद्धत्री नमस्तुभ्यं विष्णोच्च प्रियवल्लभे यतो ब्रह्मादयो देवाः सृष्टिस्तित्यन्तकारिणाः नमस्तुलसीकल्याणी नमो विष्णुप्रिये शुभे नमो मोक्षप्रदेवि नाम सम्पत् प्रधायिके तुलसी पातु मां नित्यं सर्वधा कीर्तितपि स्मृतावपि पवित्रयति मानवम् नमामि शिरसा देवीं तुलसीं विलासथा यां दृष्ट्वा पापि मुच्यन्ते सर्वकिल्भिषत् तुलस्या रक्षतं सर्वं जगदेधाचराचरं या विनिहन्ति पापानि दृष्ट्वा या पापिभिर्नरै नाम तुलस्यतितरं। यस्यै भत्वा बलिं कलौ कलयन्ति सुखं सर्वं स्त्रियो वैश्या तदा परे तुलस्याना परं किञ्चित् दैवतं जगति ताले यया पवित्रतो लोको विष्णुसङ्गेन वैष्णवा तुलस्या पल्लवं विष्णु शिरस्यारोपितं कलौ आरोपयति सर्वाणि शेषायां सिवरमस्तके तुलस्यं सकलदेवावसन्ति वसन्ति सततं तस्थम् अर्चये लोके सर्वान् देवान् समर्चयेत् नमस्तुलसी सर्वाग्ने पुरषोत्तम वल्लभे पाहीं मं स्रव पापीभ्यो सर्वसपत्यि